पङ्कजो विष्टरं हरिहरो वायुमहेन्द्रनळ चन्द्रभास्करं वितपाल वरुणा धर्मार्धीपालं ग्रहा प्रद्मुनं नलकुबेरं सुरगज चिन्तामणि कौस्तुभ स्वामी शक्तिधरं तुलाङ्गुलधरं कुर्वन्तु ते मङ्गलम्। ॐ सर्वमङ्गलमस्तु, सर्वविघ्नमस्तु, सर्वं शुभमस्तु। ॐ मङ्गलं भगवान् विष्णुः, मङ्गलं मधुसूदनं, मङ्गलं पुण्डरीकाख्यो श्रीमङ्गलं गरुडोध्वजः। माधव माधव वाक्यो माधव माधव हरि स्मरन्ति साधवा नित्य प्रभु सकल कार्ये माधव। जय जगन्नाथ। ॐ नमो विष्णु विष्णु विष्णु। ॐ गङ्गेश्च जमुनेश्चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधे कुरु कुरुक्षेत्रं गया गङ्गा प्रभास पुष्कराणि च तानि पुण्यतीर्थानि। ॐ श्री जगन्नाथ महाप्रभु रथ काठपूजनं संकल्पकाले भवन्ति। जय जगन्नाथ। ॐ नमो गङ्गेश जमुनेश्चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधे कुरु कुरुक्षेत्र गया गङ्गा प्रभास पुष्कराणि च तानि पुण्यतीर्थानि संकल्पकाले भवन्ति। विष्णु विष्णु विष्णु। अद्य पुण्यहनि विशिष्टे भूप्रदेशे वैशाख्यमासे शुक्लपक्षे अद्य तिथे अक्षय तृतीया नामधेयं वासरे आश्रे बुधवार आ पंडित वासर तथा ग्रह जोग लग्न मुहूर्त कांसकेषु विधि विशिष्ट विशिष्टायं पुण्यस्य गोत्र नानादि गोत्र नानादि नामधेयस्य श्री जगन्नाथ पूजा कमिटी सर्वकर्मी सर्वकर्ता सर्वजजमान सर्वदाता सर्वोद्योक्ता सर्वजजमानस्य सर्वाभीष्ट मंगल कामनार्थे श्री जगन्नाथ महाप्रभु नंदी कार्य निर्माणार्थे यथाशक्ति संकल्पं करिष्यति कुर्व्यं कदाचित् कालन्दी तटविपिनो संगीत करवो मुदाभिरिनारी वदन कमला स्वादो मधुप। ॐ रमा शम्भुर्ब्रह्मा सुरपति गणेशारचितपदो श्री जगन्नाथ स्वामी नयनपथगामी भवतु मे। ॐ नमः श्री विष्णवे नमः। ॐ नमः श्री विष्णवे नमः। ॐ नमः श्री विष्णवे नमः। ॐ नमः श्री विश्वकर्मदेवाय मावाह्यामि श्री विश्वकर्माय त्रागच्छः। ॐ नन्दिघोषरथदेवाय। ॐ नमः श्री काष्ठदेवाय नमः। काष्ठदेवाय मावाह्यामि काष्ठदेवाय अत्रागच्छः। ॐ जं ब्रह्मा वरुणं रुद्रमरुतः स्तुन्यन्तु दिवैस्तवै वेदैः सङ्गपदक्रमनिषाधै गायन्तु सामगा। ॐ ध्यानवस्ते तं तदगतो न मनसा पश्यन्ति जं जोगिनं यस्यान्तन विदुसुरासुरगणदेवाय तस्मै नमः। ॐ नमः श्री काष्ठदेवाय नमः। काष्ठदेवाय मावयामि काष्ठदेवाय अत्रागच्छ। जय जगन्नाथ। जय जगन्नाथ। ॐ नमः श्री विष्णवे नमः। विष्णवे नमः। विष्णवे नमः। ॐ तद विष्णु परमं पदः सदा पश्यन्ति सुरयं विधिवचक्षुरात् तद विष्णवे श्री काष्ठदेवाय एषामृतनैवेद्यं स्वाहा। ॐ प्राणाय स्वाहा, व्यनाय स्वाहा, समानाय शोधनाय स्वाहा, कर्मकमलार्थे प्रत्याञ्जवनं एषामृतनैवेद्यं स्वाहा। ॐ नीलाद्रौ शङ्खमध्ये सतदलकमले प्रभुरत्न सिंहासनस्थं सर्वालङ्कारयुक्तं नभोघनरुचिरं संयुक्तं चाग्रजेनं भद्राय वामभागरथचरणजूतं ब्रह्मरुद्रेन्द्रवन्द्यं देवानं सारमीशं स्वजनपरिवृतं प्रभुब्रह्मदारु स्मरामि। हे आनन्दनन्दकन्दाय प्रणतार्तिहराय च नीलाचलनिवासाय श्रीजगन्नाथाय ते नमः। ॐ नमो नन्दिघोषदेवाय नमः। श्रीताळध्वजदेवाय नमः। दर्पदलनदेवाय नमः। ॐ नमः श्री त्रिरथाय नमः। त्रिरथदेवाय मावह्यामि अत्रागच्छ यः गच्छ। इह तिष्ठ अत्र अधिष्ठानं कुरु मम पूजा गृहाणां नमः। ओं नमः एषामृत नैवेद्यं स्वाहा। ओं कस्तूरी तिलकं ललाटपटले वक्षस्थले कौस्तुभं नासाग्रे गजमुक्तिकं करतले वेणुकरे कङ्कणं सर्वाङ्गहरिश्चन्दन सुललितं कण्ठस्य मुक्तावली गोपस्त्री परिवेष्टित विजयते श्री गोपाल चूड़ामणि। ओं क्लीं कृष्णाय गोविंदाय गोपीजनवल्लभाय नमो भगवते वासुदेवाय श्री बलभद्रदेवाय जगन्नाथदेवाय सुभद्रादेव्यै सुदर्शन चक्र सहितेनं चतुर्धामूर्तये नमः। जय जगन्नाथ जय जगन्नाथ। ओं नमः कर्पूर गौरम करुणावतारं संसार सारं तु भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। नीलाम्बुज श्यामलकमलाङ्गं सीतसमारपित वामभागं प्राणमहेशैकचारुचापं नमामि रामं रघुवंशनाथम्। ओं नमः श्रीनन्दिघोष तालध्वज दर्पदलन त्रिरथाय नमः। जय जगन्नाथ जय जगन्नाथ जय जगन्नाथ जय जगन्नाथ। ରହିବ।